ओम श्री गणेशाय नमः। अथ श्री गणपत्यथर्वशीर्षम्। हरिः ओम नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः। त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते। सर्वं जगदिदं त्वत्तस्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वमवस्थात्रयातीतः। त्वं देहत्रयातीतः। त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छ्रितगायत्री छन्दः गणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथ श्री गणेशावतारस्तोत्र। आङ्गिरस उवाच अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि। संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान्। अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः। मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः।
एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः लम्बोदरावतारो वै क्रोधासुरनिबर्हणः आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च विमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः येषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपाश्च अष्टौ विघ्नरणाः स्मृतः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रक संयोगे मौनभावश्च समाधिः प्राप्यते जनेः अयोगे गणराजस्य भजने नैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्मसुपुत्रक न योगात्मपरं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुह्यं कथितं वत्सलेलिखं भजत्वं सर्वभावेन गणेशं ब्रह्मनायक पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादि प्रदं भावि न संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायक भक्तिदृढकरं चैव भविष्यति न संशयः अथ श्री ऋणहर गणेशस्तोत्रम् कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं पप्रच्छ नगकन्यकां पार्वत्युवाच देवेश परमेशानं सर्वशास्त्रार्थपारग उपायं ऋणनाशस्य कृपया वद साम्प्रतं श्रीशिव उवाच सम्यक् पृष्ठं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय विनियोगः
ॐ अस्य श्री ऋणहर महागणपतिस्तोत्रस्य सदाशिव ऋषिः अनुष्टुप् छन्दः। श्री ऋणहर महागणपतिर्देवता ग्लौं बीजं गः शक्तिः गौं कीलकं मम ऋणनाशने जपे विनियोगः। अथ ध्यानं सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्यां गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरमस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फडन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेशऋणं छिन्धि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत्। अस्यैवायुतसंख्याभिः पुरश्चरणमीरितं लक्ष्यमावर्तनात् सम्यग् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। हरिः ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हरतासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते। सर्वं जगदिदं त्वत्तस्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वमवस्थात्रयातीतः।
त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छ्रितगायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणां रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथ श्री गणेशावतारस्तोत्र। आङ्गिरस उवाच अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः लम्बोदरावतारो वै क्रोधासुरनिबर्हणः आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च विमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः येषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः
स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपाश्च अष्टौ विघ्नरणाः स्मृतः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रक संयोगे मौनभावश्च समाधिः प्राप्यते जनेः अयोगे गणराजस्य भजने नैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्मसुपुत्रक न योगात्मपरं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुह्यं कथितं वत्सलेलिखं भजत्वं सर्वभावेन गणेशं ब्रह्मनायक पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादि प्रदं भावि न संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायक भक्तिदृढकरं चैव भविष्यति न संशयः अथ श्री ऋणहर गणेश स्तोत्रम् कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरम् षडाम्नाय समायुक्तम् अप्रच्छनगकन्यकां पार्वत्युवाच देवेश परमेशानं सर्वशास्त्रार्थपारग उपायं ऋणनाशस्य कृपया वद साम्प्रतं श्रीशिव उवाच सम्यक् पृष्ठं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय विनियोगः ॐ अस्य श्री ऋणहर महागणपतिस्तोत्रस्य सदाशिव ऋषिः अनुष्टुप् छन्दः श्री ऋणहर महागणपतिर्देवता ग्लौं बीजं गः शक्तिः गौं कीलकं मम ऋणनाशने जपे विनियोगः अथ ध्यानम् सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्यां गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः
सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे इदं ऋणहरमस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फडन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः ॐ गणेशऋणं छिन्धि वरेण्यं हुं नमः फट् इमं मन्त्रं पठेदं ते ततश्च शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् क्षणमासं प्रियतां व्रजेत् बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसंख्याभिः पुरश्चरणमीरितं लक्ष्यमावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हरतासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छ्रितगायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं
स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथ श्री गणेशावतारस्तोत्र। आङ्गिरस उवाच अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि। संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान्। अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः। मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः। मदासुरस्य हन्ता स आखुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः। मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः। गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः। लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः। लम्बोदरावतारो वै क्रोधासुरनिबर्हणः। आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः। मयूरवाहनश्चायं सौरमात्मधरः स्मृतः। विघ्नराजावतारश्च शेषवाहन उच्यते। ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः। धूम्रवर्णावतारश्च विमानासुरनाशकः। आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते। एतेष्टौ ते मया प्रोक्ता गणेशांशा विनायकाः। येषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः। स्वानन्दवासकारी स गणेशानः प्रकथ्यते। स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्च अष्टौ विघ्नरणाः स्मृतः। स्वानन्दभजनेनैव लीलास्तत्र भवन्ति। माया तत्र स्वयं लीना भविष्यति सुपुत्रक। संयोगे मौनभावश्च समाधिः प्राप्यते जनेः। अयोगे गणराजस्य भजने नैव सिद्ध्यति। मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा। योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः। तत्र शान्तिः समाख्याता योगरूपा जनः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्टा सर्वब्रह्मसुपुत्रक। न योगात्मपरं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परं गुह्यं कथितं वत्सले लिखं। भजत्वं सर्वभावेन गणेशं ब्रह्मनायक। पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशन।
धनधान्यसमृद्ध्यादि प्रदं भावि न संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः। अथ श्री ऋणहर गणेशस्तोत्रम्। कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं पप्रच्छ नगकन्यकां पार्वत्युवाच देवेश परमेशानं सर्वशास्त्रार्थपारग उपायं ऋणनाशस्य कृपया वद साम्प्रतं। श्रीशिव उवाच सम्यक् पृष्ठं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। विनियोगः। ॐ अस्य श्री ऋणहर महागणपतिस्तोत्रस्य सदाशिव ऋषिः अनुष्टुप् छन्दः। श्री ऋणहर महागणपतिर्देवता ग्लौं बीजं गः शक्तिः गौं कीलकं मम ऋणनाशने जपे विनियोगः। अथ ध्यानम्। सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्यां गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरमस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फडन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेशऋणं छिन्धि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् क्षणमासं प्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत्। अस्यैवायुतसंख्याभिः पुरश्चरणमीरितं लक्ष्यमावर्तनात् सम्यग् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। हरिः ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम्
अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छ्रितगायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथ श्री गणेशावतारस्तोत्र। आङ्गिरस उवाच अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः
लंबोदरावतारो वै क्रोधासुरनिबर्हणः आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः। विघ्नराजावतारश्च शेषवाहन उच्यते। ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः। धूम्रवर्णावतारश्च विमानासुरनाशकः आकुवाहनतां प्राप्तः शिवात्मकः स उच्यते। एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः येषां भजनमात्रेण स्वस्वब्रह्म प्रधारकाः। स्वानन्दवासकारी स गणेशानः प्रकथ्यते। स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्च अष्टौ विघ्नरणाः स्मृतः। स्वानन्दभजनेनैव लीलास्तत्र भवन्ति। माया तत्र स्वयं लीना भविष्यति सुपुत्रक। संयोगे मौनभावश्च समाधिः प्राप्यते जनेः। अयोगे गणराजस्य भजने नैव सिद्ध्यति। मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा। योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः। तत्र शान्तिः समाख्याता योगरूपा जनः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक। न योगात्मपरं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परं गुह्यं कथितं वत्सले लिखं। भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं। पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं। धनधान्यसमृद्ध्यादि प्रदं भावि न संशयः। धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं। भक्तिदृढकरं चैव भविष्यति न संशयः। अथ श्री ऋणहर गणेशस्तोत्रम्। कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं पप्रच्छ नगकन्यका। पार्वत्युवाच देवेश परमेशानं सर्वशास्त्रार्थपारग। उपायं ऋणनाशस्य कृपया वद साम्प्रतं। श्रीशिव उवाच सम्यक् पृष्ठं त्वया भद्रे लोकानां हितकाम्यया। तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। विनियोगः। ॐ अस्य श्री ऋणहर महागणपतिस्तोत्रस्य सदाशिव ऋषिः अनुष्टुप् छन्दः। श्री ऋणहर महागणपतिर्देवता। ग्लौं बीजं गः शक्तिः गों कीलकं मम ऋणनाशने जपे विनियोगः। अथ ध्यानम्। सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं। ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं। सृष्ट्यादौ ब्रह्मणा सम्यक्
पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्यां गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरमस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फडन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेशऋणं छिन्धि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत्। अस्यैवायुतसंख्याभिः पुरश्चरणमीरितं लक्ष्यमावर्तनात् सम्यग् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। हरिः ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते। सर्वं जगदिदं त्वत्तस्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वमवस्थात्रयातीतः। त्वं देहत्रयातीतः। त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपं
अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छ्रितगायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथ श्री गणेशावतारस्तोत्रम्। आङ्गिरस उवाच अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः लम्बोदरावतारो वै क्रोधासुरनिबर्हणः आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च विमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांशा विनायकाः येषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपाश्च अष्टौ विघ्नरणाः स्मृतः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रक संयोगे मौनभावश्च समाधिः प्राप्यते जनेः अयोगे गणराजस्य
भजने नैव सिद्ध्यति। मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा। योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः। तत्र शान्तिः समाख्याता योगरूपा जनः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्टा सर्वब्रह्मसुपुत्रक। न योगात्मपरं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परं गुह्यं कथितं वत्सले लिखं। भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं। पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं। धनधान्यसमृद्ध्यादि प्रदं भावि न संशयः। धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं। भक्तिदृढकरं चैव भविष्यति न संशयः। अथ श्री ऋणहर गणेशस्तोत्रम्। कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं पप्रच्छ नगकन्यका। पार्वत्युवाच देवेश परमेशानं सर्वशास्त्रार्थपारग। उपायं ऋणनाशस्य कृपया वद साम्प्रतं। श्रीशिव उवाच सम्यक् पृष्ठं त्वया भद्रे लोकानां हितकाम्यया। तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। विनियोगः। ॐ अस्य श्री ऋणहर महागणपतिस्तोत्रस्य सदाशिव ऋषिः अनुष्टुप् छन्दः। श्री ऋणहर महागणपतिर्देवता। ग्लौं बीजं गः शक्तिः गौं कीलकं मम ऋणनाशने जपे विनियोगः। अथ ध्यानम्। सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं। ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्यां गणनाथः प्रपूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरमस्तोत्रं तीव्रदारिद्र्यनाशनम्। एकवारं पठेन्नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फडन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्धि वरेण्यं हुं नमः फट्।
इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत् बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसंख्याभिः पुरश्चरणमीरितं लक्ष्यमावर्तनात् सम्यग् वाञ्छितं फलमाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः।